हरिः ॐ जातवेदसे सुनवामसो ममरति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये से नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पोश्च पृथ्वी बहुला न उर्वी भवातोकायतनयाय संयोः विश्वानिनो दुर्गः जातवेदः सिन्धुन्न नावा दुरितातिपर्षे अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यविता तनूनां पृतनाजितकुं समानमुग्रमग्निगुं भुवेम परमात् सतस्तात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देव अतिदुरितात्यग्निः प्रत्नोषिकमीढ्यो अध्वरेषु सनाच्च होतानव्यश्च सत्से स्वाञ्चा आग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोकइहमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गी प्रचोदयात्। शुभं वास्तु शुभं वास्तु शुभं वास्तु शिवं वास्तु शिवं वास्तु शिवं वास्तु शिवं वास्तु शुभं वास्तु शिवं वास्तु। अस्मिन् शुभदिने शुभावसरे प्रातःकाले कसारदेव्याः सन्निधाने अत्रस्थ अर्चकैः कृत अत्र स्टे होम वर्तते कसारदेवी स्टे होम इति तत्र अग्निशालायां व पाकशालायां प्रथमोद्घाटनं कृतं वर्तते। धन्यवादाः।